क्षेम स्थैर्य धैर्य विजय अभय आयुः आरोग्य ऐश्वर्य अभिवृद्ध्यर्थं धर्म अर्थ काम मोक्ष चतुर्विध फल पुरुषार्थ सिद्ध्यर्थं मनोभीष्टसिद्ध्यर्थं धनधान्याभिवृद्ध्यर्थं इह जन्मनि पूर्वजन्मनि जन्मान्तरेषु कायिक वाचिक मानसिक कृतानां प्रातकृतानां अज्ञातकृतानां समस्त दोषाणां परिहारद्वारा आदित्यादिनवग्रहाणां ये ये ग्रहाः अरिष्टस्थानेषु स्थिताः तेषां ग्रहाणां सर्वारिष्ट परिहारद्वारा शुभफल अवाप्त्यर्थं ये ये ग्रहाः शुभस्थानेषु स्थिताः तेषां ग्रहाणाम् अत्यन्त अनुकूलत्व सिद्ध्यर्थम् अखण्ड दुर्गा लक्ष्मी सरस्वतीनाम् अनुग्रह